આજે હું તમને થોડું સ્વામી વિવેકાનંદ વિશે સંસ્કૃતમાં જણાવીશ તો શાંતિપૂર્વક સાંભળવા નમ્ર વિનંતી. આદરણીય ગુરુજના, પ્રિય મિત્રાણી, સર્વેભ્યો મમ નમસ્કારા. અદ્ય અહં સ્વામી વિવેકાનन्दस्य વિષये वदामि. स्वामी विवेकानन्दः महासन्तः आसीत्. सः भारतदेशस्य गौरवः आसीत्. तस्य बाल्यनाम नरेन्द्रः आसीत्. सः गुरुं श्रीरामकृष्ण परमहंसं मानयति स्म. सः सर्वदा सत्यं वदति स्म. सः जनानां सेवा करोति स्म. स्वामी विवेकानन्दः वदति उत्तिष्ठत् जाग्रत्. अस्य अर्थः उठो जागो. वयं सर्वे स्वामी विवेकानन्दस्य आदर्शान् पालयामः. वयं सत्यं वदामः. वयं साहाय्यं कुर्मः. धन्यवाद. जय भारत, जय संस्कृत. डेमोक्रेसी